शङ्खचक्रगदाधरः लोकेषु विजये वेङ्कटेश्वरः लक्ष्मीं क्षीरसमुद्रवनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धया सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीर्लक्ष्मीश्च वरलक्ष्मीश्च प्रसन्ना मम सर्वदा लगे शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते। गणपति महासरस्वती महालक्ष्मी दुर्गा देवता शिरडी साईनाथ देवता श्री भवानी शंकर देवता अल्वेल्ली वेंकटेश्वर देवता अष्टलक्ष्मी महालक्ष्मी देवता ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि उपचायन गणपति ओम सुमुखाय नमः ओम एकदंताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लम्मः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम गजाननाय नमः ओम वक्तायकाय नमः ओम श्रीमन्महागणपतये नमः ओम केशवाय नमः ओम नारायणाय नमः ओम हिरण्यवर्णां देवसखकीर्तस्य मणिनाथः रागभ्रोतस्मिराश्रेष्मिन् कीर्तिमर्धं ददातु मे गन्धद्वारां दुराधुषां नित्यपुष्टाङ्गलेशिनी ईश्वरेयं सर्वभूतानां तामिहो भक्वये श्रियं वसोधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानुतपसानुदन्तमायान्तरायास्य वाक्याः लक्ष्मी रागभ्रोतस्मिराश्रेष्मिन् कीर्तिवृद्धिं ददातु मे निर्मदमे गृहाद्वारां दुराधर्षां नित्यपुष्टाङ्गरीषिणी ईश्वर्यगं सत्यमशीमहि वधूनागं रोपवन्नस्य मयश्रियतां यशः अर्धमेन प्रजा भूता मयि सम्भवे कुले मातरं पद्ममालिनी आपस्निजन्तस्निग्धानि चिक्ले दिवसमे गृहे निज देवीं मातरगं श्रियं वासय मे कुले सूर्यां हिरण्मयीं लक्ष्मीस्यां हिरण्यं विन्देयं प्रबोधन्दास्यो स्वाहां विन्देयं पुरुषानहं श्रीर्मे भजमहे तन्नो लक्ष्मी प्रचोदयात् सम्राजिञ्ज विराजिञ्ज भित्रे तदश्रीरस्तो समस्तमङ्गलानि भवन्तु नित्यश्रीरस्तो नित्यमङ्गलाय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाचार्य पुरोगमैः श्लोकाय मङ्गलम् गौरेसुताय हराय आञ्जनेयाय मङ्गलम् पौत्रे सततां वर्धतां दीर्घमायुः प्रिये जातश्रियं वसानामृतत्वमाय भवानि यस्समिदामितद्रौ गङ्गूर्यासिनी वाले या रागाया सरस्वती इन्द्राणीमप्पपोतये वरुणानि स्वस्तये यस्वृतो कीरिनामन्यो मर्त्यो वर्चो जोहवेमि विजयमष्टकम्यार्धप्र दिग्विजयमस्तु वां देवस्य गृहे गृहे देवस्य गृहे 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 मुनयोर्गृहे गृहे मुनयः मुनयोर्वसन्ति दीर्घमायुः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते।
Sorry, should have long. ఏ సంబంధం లేదు నాకు అబ్బాయి ఎవరుతారా వాడికి చైతన్యకి బాగుండలేదు వీడికి సంబంధం లేదు నాకు కూడా సర్జరీ as usual. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके नमोऽस्तुते हरिः ओं स्वस्ति नो आमिनः स्वस्ति पूषा असुरो ददातुना स्वयमुपद्रवामहे सोमं स्वस्ति भुवनस्य यस्पति भगणं स्वस्ति नो अजिते कृते स्वस्ति जानता सङ्गमेमहि स्वस्यानन्दारिष्टने महि महन्द्रसखा समुच्च बृहद्यसो नामि मामारुहेम गोमुचमाङ्गीरसङ्घयम् प्रयतमानि शरणं प्रवक्ष्ये स्वस्तितमं शुभं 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 शुभम् श्रिये जातसंवसान अमृतत्वमाय भवानि सत्य समितामि धत्रौ गङ्गोर्यासिनी रागाय सरस्वती इन्द्राणीमुपभूतये वरुणानि स्वस्तये यस्तौदकीर्णो जातवेदसः उलोकमग्रिकृण्व सोनगं सपुत्रिणं वीरमन्तं गोमन्तकं रयेण सतेन स्वस्ति स्वाम इमे श्रियै सुगन्धै वक्षस्थलैः प्रमोदमानैरभिमन्यमानैः पौत्रैः सततां वर्धतां दीर्घमायुः బాబుగారు తండ్రిగా నీ గురువుతో కొట్టావా వాళ్ళ గురువు వచ్చారు Action. Iron Creations, production number 1, moved from short, cut this. Action. All the best to you. All the best to you. Take time to recover from the shock. When I first met her, I asked her to explain her about that. Then there was some Group.